श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। श्रीयतिराजसप्ततिः श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा ह्यदि। कमप्याद्यं गुरुं वन्दे कमलागृहमेदिनं प्रवक्ता छन्दसां वक्ता पञ्चरात्रस्य यः स्वयं सह धर्मचरीं शौरेः सन्मन्त्रितजगद्विताम् अनुग्रहमयीं वन्दे नित्यमज्ञातनिग्रहां। वन्दे वैकुण्ठसेनान्यं देवं सूत्रवतीसकं यद्वेत्र शिखरस्पन्दे विश्वमेतदव्यवस्थितं। यस्य सारस्वतं स्रोतो वकुलामोदवासितं श्रुतीनां विश्वमायालां शठारिं तमुपास्महे। नाथेन मुनिना तेन भवेयं नाथवाहनं यस्य नैगमिकं तत्त्वं हस्तामलकतां गतां। नमस्याम्यरविन्दां च नाथभावे व्यवस्थितं शुद्धसत्त्वमयं शौरेः अवतारमिवापरम्। नुञ्जत क्षमायोगम् अपुण्यजनवादकम् अस्पृष्टमदरागं तं रामं तुर्यमुपास्महे। विगाहे यामुनं तीर्थं साधु बृन्दावने स्थितं निरस्तजिह्नगस्पर्शे यत्र कृष्णः कृतादरः। दयानिघ्नं यतीन्द्रस्य देशिकं पूर्णमाश्रये येन विश्वसृजो विष्णोः अपूर्यत मनोरथः। प्रणामं लक्ष्मणमुनिः प्रतिगृह्णातु मामकं प्रसादयति यत्सूक्तिः स्वाधीनपतिकां श्रुतिम्। उपवीति नमबूर्ध्वपुण्ड्रवन्तं त्रिजगत्पुण्यफलं त्रिदण्डहस्तं शरणागतसातवाहमीडे शिखया शेखरिणं पतिं यतीनां प्रतयन् विमतेषु तीक्ष्णभावं प्रभुरस्मत् परिरक्षणे यतीन्द्रः अपृथक् प्रतिपन्नयन्म यत्त्वैः ववृधे पञ्चभिरायुधैर्मुरारेः। शमितोदय शङ्करादिगर्वः स्वबलादुद्धृत यादव प्रकाशः अवरोपितवान् श्रुतेरपाताननुरामावरजः स एष भूयः अबहुश्रुतसम्भवं श्रुतीनां जरतीनामायताय प्रचारं विनिवर्तयितुं यतीश्वरोक्तिः विदधेताः स्थिरनीति पञ्चरस्ताः। अमुना तपनातिशायि भूम्ना यतिराजेन निबद्धनायकश्रीः महती गुरुपङ्क्तिहारयष्टिः विबुधानां हृदयङ्गमा विभाति। अलूनपक्षस्य यतिक्षमाभृतः विभाति वंशे हरितत्त्वमक्षतं यद् भवाः शुद्ध सुवृत्तशीतलाः भवन्ति मुक्तावलिभूषणं भुवः। अनपाय विष्णुं पदसंश्रयं भजे कलया कयापि कलयाप्युनिञ्जितम् अकलङ्कयोगमजडाशयोदितं यतिराजचन्द्रमुपरागदूरगम्। अभिगम्य सम्यगनगाः सुमेधसः यतिचक्रवर्तिपदपद्मपत्तनं हरिभक्तदास्यरसिकाः परस्परं क्रयविक्रयार्हदशया समिन्दते। परुषातिवाद परिवाद पैशुन प्रभृति प्रभूत पतनीय पंकिला स्वदत्ते ममाद्य सुभगा सरस्वती यतिराजकीर्ति कथकैर्विशोदिता। अनुकल्पभूतमुरवित्प्रदं सताम् अजहन्त्रिवर्गमपवर्गवैभवं चलचित्तवृत्तिविनिवर्तनौषधं शरणं यतीन्द्रचरणं वृणीमहे। श्वसितावधूतपरवादिवैभवाः निगमान्तनीतिजलदे स्थलस्पृशः प्रतिपादयन्ति गतिमापवर्गिकीं यति सार्वभौमपदसात्कृताशयाः। मूले निविश्य महतां निगमद्रुणामाणां मुष्णान् प्रतारकभयं धृतनैकदण्डः। रङ्गेश भक्तजनमानसराजहंसः रामानुजः शरणमस्तु मुनिः स्वयं नः। सन्मन्त्रविक्षिपति संयमिनां नरेन्द्रः संसारजिह्नगमुखैः समुपस्थितं नः। विश्वक्ततं विषयलोभविषं निजाभिः गाढानुभावगरुडध्वजभावनाभिः नाथः स एष यमिनां नखरश्मिजालैः अन्तर्निलीनमपनीय तमोपदिमदीयं। विज्ञानचित्रमनगं लिखतीव चित्ते व्याख्यानकेलिरसिकेन कराम्बुजेन उद्गृह्णतीमुपनिषत्सु निगूढमर्थं चित्ते निवेशयितुमल्पधियां स्वयं नः।
पश्येम लक्ष्मणमुनेः प्रतिपन्नहस्ताम् उन्निद्रपद्मसुभगामुपदेशमुद्राम् आकर्षणानि निगमान्तसरस्वतीनाम् उच्चाटतानि बहिरन्तरु पप्लवानाम् पथ्यानि घोरभवसञ्ज्वरपीडितानां ह्यद्यानि भान्ति यतिराजमुनेर्वचांसि शीतस्वभावसुभगानुभवशिखावान् दोषावमर्दनियतोन्नति रोषधीशः तापानुबन्धशमनस्तपनः प्रजानां रामानुजो जयति सम्बलि तत्रिधामा जयति सकलविद्यावाहिनी जन्मशैलः जनिपथपरिवृत्तिश्रान्तविश्रान्तिशाखी निखिलकुमति माया शर्वरी बालसूर्यः निगमजलधि वेलापूर्णचन्द्रो यतीन्द्रः मणिबहुमतसारा मुक्तिनिश्रेणिकेयं सहृदयहृदयानां शाश्वती दिष्टसिद्धिः शमितदुरितगन्धा संयमीन्द्रस्य सूक्तिः परिचितगहनानः प्रस्नुवीत प्रसादं भवमरुपरिखिन्नस्फीतपानीयसिन्धुः दुरितरहित कुल्या श्रुतिनयनसनाभिः शोभते लक्ष्मणोक्तिः नरकमथनसेवा स्वादना डिन्मदानः हरिपदमकरन्दस्यन्दिनः संश्रितानाम् अनुगतबहुशाखास्ताप मूलयन्ति शमितदुरितगन्धाः संयमीन्द्रप्रबन्धाः कतकजनमनीषा कल्पना कल्पवृक्षाः नानाभूतैर्जगति समयैर्नर्मलीलां विदित्सो अन्त्यं वर्णं प्रतयति विभोरादिमव्यूहभेदे विश्वं त्रातुं विषयनियतं व्यञ्चितानुग्रहः सन् विश्वक्सेनो यतिपरभूद्रेऽत्र सारा श्रीदण्डः लक्ष्यं बुद्धे रसिकरसनालास्य लीलानिदानं शुद्धास्वादं किमपि जगति श्रोत्र दिव्याशौदं नः लक्ष्म्या लक्ष्मैः सितजलदिवद्भ्रान्ति तात्पर्यरत्रैः लक्ष्मीकान्तस्फटिकमुकुरो लक्ष्मणार्योपदेशः स्थितिमवधीरयन्त्यतिमनोरथसिद्धिमन्थि यतिपतिसम्प्रदायनिरपायधनोपचिताः मधुकरमौलिदग्नमददन्तुरदन्ति घटा करटकटाहवादिगणशीकरशोभिरितां निरुपतिरङ्गवृत्तिरसिकानभिताण्डवयन् निगमविमर्शकेलिरसिकौर्निभृतैर्विदुत्रः गुणपरिणद्वसूक्तिदृढकोणविघट्टनया रटति दिशामुखेषु यतिराजयशः पटः इदं प्रथमसम्भवत्कुमतिजालकूलकुशा मृषामतविषानलज्वलितजीवा जीवातवः चरन्त्यमृतमक्षरं यदि पुरन्दरस्योक्तयः चिरन्तनसरस्वती चिकुरबन्धसैरन्ध्रिकाः सुदाशन सुदुर्ग्रहश्रुति समाष्टिमुष्टिन्यः कथाहवमसौगतान् कपटसौगतान् खण्डयन् मुनिर्मनसि लक्ष्मणो मृदुमुदच्छयत्यञ्चसा मुकुन्दगुणमौक्तिकप्रकरशुक्तिभिः सूक्तिभिः कपर्दिमतकर्दमं कपिलकल्पना वागुरां दुरन्त्ययमतीत्यतद्रुहिणतन्त्रयन्त्रोदरम् कुदुष्टिकुहनामुखे निपततः परब्रह्मणः करग्रहविचक्षणो जयति लक्ष्मणो यं मुनिः कनादपरिपाटिभिः कपिलकल्पनानाटकैः कुमारिलघुभाषितैर्गुरुनिबन्धनग्रन्थिभिः तथागतकथा कथाशतैस्तदनुसारि जल्पैरपि प्रतारितमिदं जगत् प्रगुणितं यतीन्द्रियोक्तिभिः कथाकलह कौतुकग्रहगृहीतकौतुस्कृत प्रताजलधि सम्प्लवग्रसन कुम्भसम्भूतयः जयन्ति सुधियो यतिक्षितिबृदन्ति कोपासना प्रभावपरिपक्त्रीप्म प्रमिति भारती सम्पदः यतीश्वर सरस्वती सुरभिताशयानां सतां वहामि चरणाम्बुजं प्रणतिशालिना मौलिना तदन्यमत दुर्मदज्वलितचेतसां वादिनां शिरस्सु निहितं मया पदमक्षणं लक्ष्यतां भजस्वयति भूपतेरनिदमादिदुर्वासना कदद्वपरिवर्तनश्रमनिवर्तिनीं वर्तनीं लभस्व हृदय स्वयं रतपदायुधानुग्रह द्रुत
प्रह्यतिनि सृटदुरितदुर्वृतिं निवृत्तिं कुमतिविहितग्रन्थग्रन्थि प्रभूतमतान्तर गहिलमनसः पश्यन्त्यल्पां यतीश्वरभारतीं विकटमुरभिदक्षः पीठी परिष्करणोचितः कुलगिरितुलारोहो भावी क्रियानिव कौस्तुभः स्थविरनिगमतस्थो मस्तेयां यतीश्वरभारतीं कुमतिफणितिक्षोभक्षीभाः क्षिपन्तु भजन्तु वा रसपरिमलश्लाघाघोषस्फुटभेदनं लवणवनिजः कर्पूरार्द्रं किमित्यभिमन्वते वहति महिलामाद्यो वेदाश्रयी मुखैः वरतनुतया वामो भागः शिवस्य विवर्तते तदपि परमं तत्त्वं गोपीजनस्य वशं वदं मदनकदनैर्न क्लिश्यन्ते यतीश्वर संशयाः निगमपति कच्छाया शाकी निराशमहानिधिः महितविविच्छात्रश्रेणी मनोरथ सारथिः त्रिभुवनतमः प्रत्यूषोऽयं त्रिविद्यशिखामणिः प्रतयति यदीक्ष्मामृत् पारावरीमवि पर्ययां जडमति मुधा दन्तादन्तिव्य तौषध सिद्धयः प्रमतिनिधयः प्रज्ञाशाली प्रपाल नयष्ठयः श्रुतिसुरभयः शुद्धानन्दाभिवर्षुक वारिदाः यमगतिकथा विच्छेदिन्यो यतीश्वर सूक्तयः प्रतिकलमिह प्रत्युक्तत्वावलोकनदीपिकाः लोकनदीपिकाः यतिपरबृढग्रन्थाञ्चितां निरन्तरयन्तिनः अकुलशपरज्ञानोत्सुक्यक्षुधातुरदुर्दशा परिणतफलप्रत्यासीदत्फले ग्रहि सुग्रहाः मुकुन्दाग्रिश्रद्धा कुमुदवन चन्द्रापतपनिभाः मुमुक्षामक्षोभ्यां ददति मुनिबृन्दारकगिरः स्वसिद्धान्तद्वान्तस्थिरकुतुकटुर्वादिपरिषद् दिवाभीतप्रेक्षा दिनकर समुत्थानपुरुषाः निराबाधा बोधायन फणितिनिष्यन्द सुभगाः विशुद्धोपन्यासव्यति विदुरशारीरकनयाः अकुण्ठैः कल्पन्ते यतिपतिनिबन्धा निजमुखैः अनिद्राणप्रज्ञानसदमनिवेदाय सुधियां विकल्पाटोपेन श्रुतिपथमशेषं विघटयन् यदृच्छा निर्दिष्टे यतिनृपदी शब्दे विरमति वितण्डाहन् कुर्वत् प्रतिकथक वेतण्डपृतना व्यातव्यापारव्यतिमतन संरभ्यकलहः प्रतिष्ठातर्कानां प्रतिपदमृचां दामयजुषां परिष्कारः साम्नां परिपणमथर्वाङ्गिरसयोः प्रदीपस्तन्वानां प्रतिकुतिरसो तापसगिरां प्रसक्तिं संवितेः प्रदिशति यतीशानफणितः हतावद्ये हद्ये हरिचरणपङ्केरुहयुगे निबध्नन्त्यैकान्यं किमपि यति भूभृत्फणितयः शूनासीरकस्कन्दद्रुहिणहरहेरं बहुत भृक् प्रवेशादिक्षुद्रप्रणतिपरिहार प्रतिब्रुवः यथा भूतस्वार्ता यतिनृपति सूक्तिर्विजयते सुधा सन्दोहाब्धिः सुचरितविभक्तिः श्रुतिमतां कथाद्रुप्यत्कौतुस्कतकलहकोलाहलहत त्रिवेदी निर्वेदप्रशमन विनोदप्रणयनी श्रुतिश्रेणी चूडापदबहुमते लक्ष्मणमते स्वपक्षस्तान् दोषान् विततमतिरारोपयति यः स्वहस्तेनोक्षिप्तैः सकलु निजगात्रेषु बहुलं गलद्विर्जम्बालैर्गगनतलमालिम्पति जडः निरालोके लोके निरुपदि परस्नेहभरितः यतिष्माभृदीपो यदि न किल जाज्वल्यत इह अहङ्कारध्वान्तं विजहति कथङ्कारमनगाः कुतर्कव्यालौगं कुमतिमत पातालकुहरं यतिष्मां दृष्टं मतमिह नवीनं तदपि किं ततः प्रागे वाण्याद्वदक तदपि किं वर्णनिकषे निशां यन्तां यद्वा निजमत्त तिरस्कारविगमात् निरातङ्काष्टङ्कद्रमिडकुह देव प्रभृतयः सुदासारं श्रीमद्यतिवरभुवः श्रोत्रकुहरे निश्चिन्तन्ति न्यञ्च निगमगरिमानः फणितयः यदा स्वादाभ्यास प्रचयमहि मोल्लासितधियां सदा स्वाद्यं काले तदमृतमनन्तं सुमनसाम्
यतिक्षोणिर्भर्तुर्यदिदमणि दुम्भोगजनता शिरः श्रेणीजुष्टं तदिह दृढबन्धं प्रभवति अविद्यारण्यानि कुहरविहरन् मामकमनः प्रमदन्मातङ्गप्रथमनिगलं पादयुगलं सवित्रीमुक्तानां सकलजगदेन स्प्रशमनी गरीयोभिस्तीर्थैरुपचितरसा यामुनमुखैः निरुच्छेदा निम्नेतरमपि समाप्य लावयति मां यदृच्छा विक्षेपाद्यति पतिदया दिव्यतटिनी चिन्ताशेषदुरर्थदन्तुरवचः कन्ताशतग्रन्थिलाः सिद्धान्तान् समिन्दते यति प्रतिग्रन्थानुसन्धायिनी मुक्ता शुक्तिविशुद्धसिद्धतटिनी चूडापदः किं कुल्यां कलयेत खण्डपरशुर्मण्डूकमञ्जूषिकाम् वन्दे तं यमिनां दुरन्दरमहं मानान्धकाराद्रुहा पन्तानां परिपन्थिनां निजदृशा रुन्दानमिन्धानया दत्तं येन दया सुधाम्बुनिधिना पीत्वा विशुद्धं पयः कालेन करिशैलकृष्णजलध काञ्चादिकं वर्षति काषायेन गृहीतपीतवसना दण्डे श्रीभिर्मण्डिता सा मूर्तिर्मुरमर्दनस्य जयति त्रयन्तसंरक्षिणी यत्प्रख्यापिततीर्थवर्तितदीयामभ्यस्यतां यद्गुणान् आसिन्दोरनिदं प्रदेशनियता कीर्तिः प्रजार्गतिनः लिप्से लक्ष्मणयोगिनः पदयुगं रत्या परागच्छतः रक्षारोपणधन्यसूरिपरिषत् सीमन्तसीमन्तिकां भिक्षापर्यटनचनेषु बिभ्राञ्चके किल्विषा यदिन्या समिषेण पत्रमकरे मुद्रां समुद्राम्बरा नानातन्त्रविलोपितेन मनसा निर्नीत दुर्नीतिभिः कष्टं कुत्सितदुष्टिभिर्यति पतिरोदेश वैदेशिकैः व्यासोहासपदीकृतः परिह्यतः प्राचेतसश्चेतसः क्लुप्तः केलिशुकः शुकः स च मुदा बाधाय बोधायनः अर्त्यातिष्ठति मामिका मतिरसावजन्म राजन्वती पत्यां संयमिनामनेन जगता मत्याहि तच्छेदिना यत्सारस्वत दुग्धसागरसुधासिद्धौषधास्वादिनं प्रस्वापायन भोभीतिभा भगवन् माया महायामिनी शुद्धादेशवशं वदीकृतयति चोणीश वाणीशता प्रत्यादिष्टबहिर्गतिः श्रुतिशिरः प्रासादमासीदति दुग्धो धन्वद पत्यसन्निधि सदा समोद दामोदर स्नानालोकन दौर्ललित्य ललितोन्मेषा मनीषा मम आस्तां नाम यतीन्द्र पद्धतिजुषा माजान शुद्धामतिः तच्छा व्याज विदग्धमुग्धमधुरं सारस्वतं शाश्वतं को वा चच्चुरुदञ्चयेदपि पुरः साटोपतर्कच्छटा शस्त्राशस्त्रिविहारसंभृतरणा स्वादेषु वादेषु नः पर्याप्तं पर्यचैषं कनचरणकथा माक्षपदं शिशिचे मीमांसा मांसलात्मा समजनिषमुः साङ्ख्ययोगौ समाख्यम् इत्थं तैस्तेर्यदीन्द्रदृढित बहुमृषां तत्र कान्तारपान्तैः अन्तर्मोहक्षपान्दरैः किमिह नाश्चिन्तनीयं तनीयः गाता तातागतानां गलति गमनिका कापिली क्वापि लीना क्षीणा कानादवानी द्रुहिण हरगिरः सौरभं नारभन्ते क्षामा कौमारी लोक्तिर्जगति गुरुमतं गौरवद्दूरवान्तं कः शङ्करादेर्भजति यतिपतो भद्रवेदीं त्रिवेदीं विश्वगव्यापिन्यगान्धे यति नृपति यशः सम्पदे कार्णवेस्मिन् श्रद्धाशुद्धावगाहेः शुभमतिभिरसो वेङ्कटेशो विषिक्तः प्रज्ञादौर्जन्य गर्जत्पतिकथक कवचस्थूलवातूलवृत्या सपत्तत्या सारवत्या समतनुत सतां प्रीतिमेतां समेताम् अशामतङ्गजगनान्नविशनवेगान् पादेयति क्षितिभृतः प्रसभं निरुन्दान् कार्यकथाहव कुतूहलिभिः परेषां कर्णे स एष कवितार्किक सिंहनादः उपशमित दृष्टिविप्लवानाम् उपनिषदामुपचारदीपिकेयं
कबलितभगवद्विभूतियुग्मां दिशतु मतिं यतिराजसप्तर्तिनः करतलामलकीकृतसत्पथाः श्रुतिवतंसितसूनृतसूक्तयः दिवसतारकयन्ति संवत्सरान् यतिपुरन्दरसप्ततिसादराः इति श्रीयतिराजसप्ततिः समाप्ता। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।